श्री गणेशाय नमः। अथ श्री आदित्य हृदय स्तोत्रम् विनियोगः। ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री अगस्त्य ऋषिः अनुष्टुप् छन्दः। श्री आदित्य हृदय भूतो भगवान् ब्रह्मा देवता। ओम बीजं रश्मिमतिरिति शक्तिः। ओम तत्सवितुरित्यादि गायत्री कीलकां निरस्ता शेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामगस्तो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यं मक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूज्यस्य विशस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हीश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः पितरौ वशवो साध्या ह्यशनौ मरुतो मनुः वायुर्वह्निः प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरून्मथनः शम्भुस्त्वस्ता मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिति पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभेदी ऋखयजुः शामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तवो निविघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतां तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च
यानि कृत्यानि लोकेषु सर्व एषा रविः प्रभुः एनमापत्सु पृच्छेषु कान्तादेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजस्यैनमैकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वं वधिष्यसि एवमुक्ता तथागस्तु जगाम च यथागतम् एतच्चुक्त्वा महातेजा नष्टशोकाभवत्तदा धारयामः सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतुभवात् अथ रविर्वदन् निरीक्ष रामं मुदितमना परमं प्रियश्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति सूर्यद्वादशनाम स्तोत्रम् ॐ सुं सूर्याय नमः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदश्वश्च अष्टमं तविभावसुः नवमं दिनकरः प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयो मूर्तिः द्वादशं सूर्य एव च श्री सूर्य प्रातः स्मरणं प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंषि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्ममचिन्तरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिर्ब्रह्मेन्द्रपूर्वकसुरैरनुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानो प्रातः प्रातः पठेत्तु यः स सर्वव्याधिविनिर्मुक्तः परं सुखमवाप्नुयात्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामगस्तो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यं मक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूज्यस्य विशस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हि स तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमां पितरौ वशवो साध्या ह्यशनौ मरुतो मनुः वायुर्वह्निः प्रजा प्राणा ऋतुकर्ता प्रभाकरः
आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रून्मथनः शम्भुस्त्वस्ता मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिति पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभेदी ऋखयजुः शामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तवो निविघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदैव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजस्यैनमैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्ता तथागस्तु जगाम च यथागतम् एतच्चुक्त्वा महातेजा नष्टशोका भवत्तदा धारयामः सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता बधे तस्य धृतुभवात् अथ रविर्वदन् निरीक्ष रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति सूर्यद्वादशनाम स्तोत्रम् ॐ सुं सूर्याय नमः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदश्वश्च अष्टमं तविभावसुः नवमं दिनकरः प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयो मूर्तिः द्वादशं सूर्य एव च श्री सूर्य प्रातः स्मरणं प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ
ब्रह्माहरात्मकमलक्ष्ममचिन्तरूपम् प्रातर्नमामि तरणिं तनुवाङ्मनोभिर्ब्रह्मेन्द्रपूर्वकसुरैरनुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानो प्रातः प्रातः पठेत्तु यः स सर्वव्याधिविनिर्मुक्तः परं सुखमवाप्नुयात्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामगस्तो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यं मक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्य विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हीश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः पितरौ वशवो साध्या ह्यशनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वस्ता मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिति पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभेदी ऋखयजुः शामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तवो निविघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्
वेदासकृतवश्यैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एषा रविः प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। पूजस्यैनमैकाग्रो देवदेवं जगत्पतिम्। एतत् त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्ता तथागस्तु जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोका भवत्तदा। धारयामः सुप्रीतो राघवः प्रयात्मवान्। आदित्यं प्रेक्ष्य विजबत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता बधे तस्य धृतोऽभवत्। अथ रविर्वदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः। निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। सूर्यद्वादशनाम स्तोत्रम्। ॐ सुं सूर्याय नमः। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पंचमं तु सहस्रांशुः, षष्ठं त्रैलोक्यलोचनः, सप्तमं हरिदश्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरः प्रोक्तो, दशमं द्वादशात्मकः, एकादशं त्रयो मूर्तिः, द्वादशं सूर्य एव च। श्री सूर्य प्रातः स्मरणं। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं। रूपं हि मण्डलमृचोऽथ तनुर्यजुंषि। सामानि यस्य किरणा प्रभवादिहेतुं। ब्रह्माहरात्मकमलक्ष्ममचिन्त्यरूपं। प्रातर्नमामि तरणिं तनुवाङ्मनोभिर्ब्रह्मेन्द्रपूर्वकसुरैरनुतमर्चितं च। वृष्टिप्रमोचनविनिग्रहहेतुभूतं। त्रैलोक्यपालनपरं त्रिगुणात्मकं च। प्रातर्भजामि सवितारमनन्तशक्तिं। पापौघशत्रुभयरोगहरं परं च। तं सर्वलोककलनात्मककालमूर्तिं। गोकण्ठबन्धनविमोचनमादिदेवं। श्लोकत्रयमिदं भानो प्रातः प्रातः पठेत्तु यः। स सर्वव्याधिविनिर्मुक्तः परं सुखमवाप्नुयात्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितां। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां। दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम्। उपागम्य ब्रवीद्रामगस्तो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनम्। येन सर्वान् नरीन् वत्सा समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम्। जयावहं जपे नित्यं मक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम्। चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम्। पूज्यस्य विशस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको हीश तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यमां पितरौ वशवो साध्या ह्यशनौ मरुतो मनुः।
वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रून्मथनः शम्भुस्त्वस्ता मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिति पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभेदी ऋखयजुः शामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तवो निविघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदैव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषा रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजस्यैनमैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्ता तदागस्तु जगाम च यथागतम् एतच्चुक्त्वा महातेजा नष्टशोका भवत्तदा धारयामः सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमात् सर्वयत्नेन महता बधे तस्य धृतुभवात् अथ रविर्वदन् निरीक्ष रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति सूर्यद्वादशनाम स्तोत्रम् ॐ सुं सूर्याय नमः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदश्वश्च अष्टमं तविभावसुः नवमं दिनकरः प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयो मूर्तिः द्वादशं सूर्य एव च श्री सूर्य प्रातः स्मरणं प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं
रूपं हि मण्डलमृचोऽथ तनुर्यजुंषि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्ममचिन्तरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिर्ब्रह्मेन्द्रपूर्वकसुरैरनुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानो प्रातः प्रातः पठेत्तु यः स सर्वव्याधिविनिर्मुक्तः परं सुखमवाप्नुयात्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामगस्तो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्य विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हीश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः पितरौ वशवो साध्या यशनो मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वस्ता मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिति पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभेदी ऋखयजुः शामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तवो निविघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः
एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषारभिः प्रभुः एनमापत्सु पृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव ओजस्यैनमैकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्ता तदागस्तु जगाम च यथागतम् एतच्चुक्त्वा महातेजा नष्टशोका भवत्तदा धारयामः सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता बधे तस्य धृतोऽभवत् अथ रविर्वदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति सूर्यद्वादशनाम स्तोत्रम् ॐ सुं सूर्याय नमः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदश्वश्च अष्टमं तविभावसुः नवमं दिनकरः प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयो मूर्तिः द्वादशं सूर्य एव च श्री सूर्य प्रातः स्मरणं प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंषि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्ममचिन्तरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिर्ब्रह्मेन्द्रपूर्वकसुरैरनुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापोघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानो प्रातः प्रातः पठेत्तु यः स सर्वव्याधिविनिर्मुक्तः परं सुखमवाप्नुयात्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामगस्तो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्य विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हि स तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः
पितरौ वशवो साध्या ह्यशनौ मरुतो मनुः वायुर्वह्निः प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रून्मथनः शम्भुस्त्वस्ता मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिति पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभेदी ऋखयजुः शामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नवग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तवो निविघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेषा वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषा रविः प्रभुः एनमापत्सु पृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव ओजस्येनमैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्ता तथागस्तु जगाम च यथागतम् एतच्चुक्त्वा महातेजा नष्टशोका भवत्तदा धारयामः सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन् निरीक्ष रामं मुदितमना परमं प्रियश्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति सूर्यद्वादशनाम स्तोत्रम् ॐ सुं सूर्याय नमः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदश्वश्च अष्टमं तविभावसुः नवमं दिनकरः प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयो मूर्तिः द्वादशं सूर्य एव च श्री सूर्य प्रातः स्मरणं
प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंषि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्ममचिन्तरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिर्ब्रह्मेन्द्रपूर्वकसुरैरनुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानो प्रातः प्रातः पठेत्तु यः स सर्वव्याधिविनिर्मुक्तः परं सुखमवाप्नुयात्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामगस्तो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्य विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हीश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः पितरौ वशवो साध्या ह्यशनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रून्मथनः शम्भुस्त्वस्ता मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिति पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभेदी ऋखयजुः शामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तवो निविघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः
एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषारभिः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजस्यैनमैकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्ता तदागस्तु जगाम च यथागतम् एतच्चुक्त्वा महातेजा नष्टशोका भवत्तदा धारयामः सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता बधे तस्य धृतुभवात् अथ रविर्वदन् निरीक्ष रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति सूर्यद्वादशनाम स्तोत्रम् ॐ सुं सूर्याय नमः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरिदश्वश्च अष्टमं तविभावसुः नवमं दिनकरः प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयो मूर्तिः द्वादशं सूर्य एव च श्रीसूर्यप्रातः स्मरणम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजुंषि सामानि यस्य किरणा प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्ममचिन्तरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिर्ब्रह्मेन्द्रपूर्वकसुरैरनुतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापोघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानो प्रातः प्रातः पठेत्तु यः स सर्वव्याधिविनिर्मुक्तः परं सुखमवाप्नुयात्।